सकलारथ सूत्र। सकलारथ प्रतिष्ठान मधिष्ठानं शिवश्रियः भूर्भुवः स्वस्तर ईशान मार्हन्त्यं प्रणिदध्महे। नामाकृतिद्रव्यभावै पुनतस्त्री जगज्जनम् क्षेत्रे काले च सर्वस्मि नर्हतः समुपास्महे। आदिमं पृथिवीनाथ मादिमं निष्परिग्रहम् आदिमं तीर्थनाथं च ऋषभस्वामिनं स्तुमः। अर्हन्तमजितं विश्व कमलाकरभास्करम् अम्लानकेवलादर्श संक्रांत जगतं स्तुवे। विश्वभव्यजनाराम कुल्या तुल्या जयन्तितः देशना समये वाचः श्री संभव जगत्पतेः। अनेकान्तमताम्बोधि समुल्लासन चन्द्रमः दद्यादमन्दमानन्दं भगवानभिनन्दनः। दुष्किरीटशाणाग्रो तेजिताङ्घ्रिनखावलिः भगवान् सुमति स्वामी तनोत्वभिमतानि वः। पद्मप्रभ प्रभोर्देह भासः पुष्णन्तु वः श्रियम् अन्तरङ्गारिमथने कोपाटोपादिवारुणः। श्रीसुपार्श्वजिनेन्द्राय महेन्द्रमहिताङ्घ्रये नमश्चतुर्वर्णसङ्ग गगनाभोगभास्वते। चन्द्रप्रभ प्रभोश्चन्द्र मरीचिनीचयोज्ज्वला मूर्तिर्मूर्तसितध्यान निर्मितेव श्रियस्तु वः। करामलकवद्विश्वं कलयन् केवलश्रिया अचिन्त्यमाहात्म्यनिधिः सुविधिर्बोधयेस्तु वः। सत्त्वानां परमानन्द कन्दोदभेद नवाम्बुदः स्याद्वादामृतनिस्यन्दी शीतलः पातु वो जिनः। भवरोगार्तजन्तुना मगदङ्कारदर्शनः निःश्रेयस श्रीरमणः श्रेयांसः श्रेयसेस्तु वः। विश्वोपकारकीभूत तीर्थकृत्कर्म निर्मितिः सुरासुरनरैः पूज्यो वासुपूज्यः पुनातु वः। विमलस्वामिनो वाचः कतकक्षोदसोदराः जयन्ती त्रिजगच्चेतो जलनैर्मल्यहेतवः। स्वयंभूरमणस्पर्धी करुणारसवारिणा अनन्तजिदनन्तां वः प्रयश्चतु सुखश्रियम्। कल्पद्रुमसधर्माण मिष्टप्राप्तौ शरीरिणां चतुर्धा धर्मदेष्टारं धर्मनाथमुपास्महे। सुधासोदरवाग्ज्योत्स्ना निर्मलीकृतदिग्मुखः मृगलक्ष्मातमः शान्तै शान्तिनाथजिनोऽस्तु वः। श्रीकुन्थुनाथो भगवान् सनाथोऽतिशयर्धिभिः सुरासुरनृनाथानामेकनाथोऽस्तु वः श्रिये। अरनाथस्तु भगवांश्चतुर्थारनभोरविः चतुर्थपुरुषार्थश्री विलासं वितनोतु वः। सुरासुरनराधीश मयूरनववारिदं कर्मद्रुन्मूलने हस्ति मल्लं मल्लीमभिष्टुमः। जगन्महामोहनिद्रा प्रत्यूषसमयोपमं मुनिसुव्रतनाथस्य देशनावचनं स्तुमः। लुठन्तो नमतां मूर्ध्नि निर्मलीकारकारणम्। वारिप्लवा इव नमेः पान्तु पादनखांशवः। यदुवंशसमुद्रेन्दुः कर्मकक्षहुताशनः। अरिष्टनेमिर्भगवान् भूयाद्वोरिष्टनाशनः। कमठे धरणेन्द्रे च स्वोचितं कर्म कुर्वति। प्रभुस्तुल्यमनोवृत्तिः पार्श्वनाथः श्रियस्तु वः। श्रीमते वीरनाथाय सनाथायाद्भुतश्रिया महानन्दसरोराज मरालायार्हते नमः। कृतापराधेऽपि जने कृपामन्थरतारयोः ईषद्बाष्पार्दयोर्भद्रं श्रीवीरजिननेत्रयोः। जयति विजितान्यतेजाः सुरासुराधिशसेवितः श्रीमान् विमलस्त्रासविरहित स्त्रीभुवनचूडामणिर्भगवान्। वीरः सर्वसुरासुरेन्द्रमहितो वीरम्बुधा संश्रिता वीरेणाभिहत स्वकर्मनिचयो वीराय नित्यं नमः। वीरातीर्थमिदं प्रवृत्तमतुलं वीरस्य घोरं तपो वीरे श्रीधृतिकीर्तिकान्तिनिचयः श्रीवीरभद्रं दिश। अवनितलगतानां कृत्रिमा कृत्रिमाणां वरभवनगतानां दिव्यवैमानिकानां इह मनुजकृतानां देवराजार्चितानां जिनवरभवनानां भावतोऽहं नमामि। सर्वेषां वेदसामाद्य मादिमं परमेष्टिनां देवाधिदेवं सर्वद्यं श्रीवीरं प्रणिदध्महे। देवोऽनेकभवार्जितोर्जितमहा पापप्रदीपानलो देवसिद्धिवधूविशालहृदया लङ्कारहारोपमः। देवोऽष्टादशदोषसिन्धूरघटा निर्भेदपञ्चाननो भव्यानां विदधातु वाञ्छितफलं श्रीवीतरागोजिनः। ख्यातोष्टापदपर्वतो गजपद सम्मेतशैलाभिद श्रीमान् रैवतक प्रसिद्धमहिमा शत्रुञ्जयो मण्डपः। वैभारः कनकाचलोर्बुदगिरी श्रीचित्रकूटादय तत्र श्रीऋषभादयो जिनवरा कुर्वन्तु वो मङ्गलम्, कुर्वन्तु वो मङ्गलम्। जय जिनेन्द्र। अविधि आशातना मिच्छामि दुक्कडम।